व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्य विचारः प्रचलति। अद्य गतिरनन्तरः इति सूत्रस्य व्याख्यानं जायमानं विद्यते। गतिरनन्तरः इत्यस्मिन् सूत्रे अत्र ते च इत्यस्मात् सूत्रात् ते इत्यनुवर्तते। अथ च तृतीया कर्मणि इति सूत्रात् कर्मणि इति पदस्य चापि अनुवृत्तिर्भवति। तेन एतस्य अर्थः सम्पद्यते कर्मवाचिनि ताप्रत्ययान्ते उत्तरपदे परे गतिः अनन्तरः पूर्वपदं प्रकृतिस्वरं लभते। यथा अत्र प्रकृतः प्रहृतः इति प्रयोगद्वयम् अत्र दत्तम् उदाहरणत्वेन। अत्र तान्तम् उत्तरपदं वर्तते क्त इति प्रकृतः, अत्र क्री इत्यस्य अनन्तरः त इति त प्रत्ययः एवमेव प्रहृतः इत्यत्रापि। तस्मिन् उत्तरपदत्वेन त इति प्रत्यये परे गतिः भवत्यत्र प्रकृतः इत्यत्र प्र इति प्र इत्यत्र प्र इति। तस्य अनन्तरं यत् पूर्वपदम् अत्र क्रि इति धातुः वर्तते तस्य प्रकृतिस्वरं भवति। अत्र धातोः प्रकृतिस्वरः कः? तत्र धातुः इति सूत्रेण अत्र धातुसंज्ञकः शब्दः तत्र अत्र अन्तोदात्तः भवति इति कृत्वा क्रिघटकः ऋकारः उदात्तः वर्तते। अतः प्रहृतः इत्यत्र क्रिघटकः ऋकारः हृघटकः ऋकारः एते उदात्ताः भवन्ति। अन्ये सर्वे ये तत्र अचः वर्तन्ते ते सर्वे अनुदात्ताः भवन्ति। इत्येवम् एतस्य विचारः। अनन्तर इति किम्? अत्र गतेः अनन्तरः तत्र गतिः अनन्तरः पूर्वपदम्। गतिः अनन्तरः पूर्वपदम् इत्यस्य तात्पर्यं वर्तते यत् गतिः संज्ञकः यः वर्तते तस्मात् अव्यवहितं यत् पूर्वपदं वर्तते। अत्र अनन्तर इत्युच्यमाने अभ्युद्धृतः समुद्धृतः इत्यत्र अभि इति उत इति सम इति उत इति अत्र गतिसंज्ञकद्वयम्। तेन अत्र अभि सम इत्यस्मात् अनन्तरः अत्र ह्रीघटकः ऋकारः न भवति इति कृत्वा अत्र न भवति। एवमेव समुदाहरितः इत्यापि बोध्यम्। व्यवहितस्य गतेः अयं स्वरः न भवति, अनन्तरे पुनः इष्यते। इत्येवं रूपेण एतस्य अत्र समाधानम् अत्र दत्तं वर्तते। कारकपूर्वस्य तु सतिशिष्टात् थाथादि स्वरे एव भवति इत्यत्रापि उच्यते। यदा कारकपूर्वपदं वर्तते कारकपूर्वपदस्य तु सतिशिष्टत्वात् थाथादिस्वर इत्युक्ते तत्र अन्त्यात् पूर्वः उदात्तः भवति इति एवं रूपेण दूरादागतः इति उदाहरणम् एतस्य दत्तं वर्तते। अनन्तरग्रहणसामर्थ्यादेव कृतग्रहणे गतिकारकपूर्वस्यापि इत्येतत् न आश्रियते। एतस्य आश्रयणमत्र न भवति। कर्मणीत्येव प्रकृतः कटं देवदत्तः
अत्र कर्मणि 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 यत्र इत्युक्तं वर्तते कर्मवाचिनिक्तान्ते प्रकृतं कटः देवदत्तः अत्र कर्तरिक्ता प्रत्ययः यस्मात् धेतुः अत्र न भवति। एवम् अत्र थाथादिस्वरापवादः अयं योगः इत्युक्ते थाथादिस्वरं प्रवाद्य गतिरनन्तरः इति सूत्रेण स्वरविधानं भवति इत्युक्तं वर्तते। एवं भूतः विचारः काशिकाग्रन्थे तस्मिन् सूत्रे वर्तते। पश्यामस्तवद्वयं भाष्यग्रन्थं भाष्ये अत्र कीदृशः विचारः समागतः। भाष्यकारः पूर्वमेव अनन्तर इति पदविषये चिन्तयति। स कथयति अनन्तरः इति किमर्थम्। अनन्तर इत्यस्य किं प्रयोजनं। केवलं गतिः इत्येव सूत्रम् अस्ति। गतिः इत्युक्ते तत्र यतोहि गतिसंज्ञकः यः भवति सः धातुयोगे भवति इति कृत्वा गतेः परः यः धातुः सः उदात्तः भवति तत्तान्ते उत्तरपदे परे एवं भवितुम् अर्हति। अथ च गतिः यद् भवति तत् अव्यवहित एव भवति। यतोहि यत् सूत्रं वर्तते गतिसंज्ञक विधायक गतिश्च उपसर्गाः क्रियायोगे उपसर्गाः क्रियायोगे उपसर्गाः क्रियायोगे प्रादयः उपसर्गसंज्ञा स्युः। एवं गतिश्च इति सूत्रं प्रादयः क्रियायोगे गतिसंज्ञकाः स्युः। तो प्रायः क्रियायोगे अव्यवहित क्रियायोगे इत्येव वक्तुं शक्यते इति रीत्या अत्र अव्यवहितत्वमेव सिद्ध्यति सतः यत् अतएव अव्यवहिते एव तत्र गतिसंज्ञा भवति उपसर्गसंज्ञा भवति इति प्रमाणं किं वर्तते। अत्र अपरं सूत्रं यद् वर्तते व्यवहिताश्च छन्दसि व्यवहितेऽपि भवति इति कृत्वा अत्र तत्र छन्दसः अतिरिक्तस्थले अव्यवहिते भवति प्रयोगः इति वक्तुं शक्यते। तो एवं रीत्या अत्र अनन्तरग्रहणं विनापि सः अर्थः स्वयमेव सिद्ध्यति। अनन्तर इति ग्रहणं किमर्थम् इति प्रश्नः भवति। अनन्तर इति किमर्थम् इति भाष्यकारस्य इत्युक्ते अदेव अत्र उदाहरणं वदति भाष्यकार इह माभूत अभ्युद्धृतम् उपसमाहृतम्। उप इत्यस्य अभि इत्यस्य मध्ये अत्र अभिहृत इत्यस्य मध्ये अत्र उति इति वर्तते। उपसमाहृतम् इत्यत्र उप इत्यस्मात् हृतम् इति मध्ये अत्र सम इति आ इति अत्र प्रादिद्वयम् अत्र वर्तते। अतः अनन्तरस्य स्वरूपं नास्ति इति कृत्वा अत्र न भवेत् इति कृत्वा अनन्तरग्रहणं कृतम्। अत्र च कैयटः अपि विचारयति किं व्यवहितगतिनिवृत्त्यर्थम् अथ अनन्तरस्यैव अपूर्वपदस्यापि गते स्थाथादि स्वरबाधनार्थं प्रकृतिस्वरविधानार्थम्। अर्थात् अत्र यत् अनन्तरग्रहणं कृतं वर्तते व्यवहितगतिनिवृत्त्यर्थम् अथ अनन्तरस्यैव अपूर्वपदस्य गतेः थाथादिस्वरः माभूत् तस्य बाधनार्थम् अथवा प्रकृतिस्वरविधानार्थम्। किमर्थम् अत्र अनन्तरग्रहणं कृतं वर्तते। अथ कृद्ग्रहणे गतिकारकपूर्वस्यापि ग्रहणम् इति परिभाषा ज्ञापनार्थम् इति अनेकार्थसम्भवात् अत्र प्रश्नः वर्तते। अभ्युद्धृतं यत् अत्र उदाहरणं दत्तं वर्तते तद्विषये कैयटः चिन्तयति। सः कथयति कृद्ग्रहणपरिभाषाक्तान्ते उद्धृतशब्दे परतः अभिशब्दस्य प्रकृतिस्वरः माभूत् इत्येवमर्थम् अनन्तरग्रहणं कृतं वर्तते। ननु च क्रियमाणेऽपि अनन्तरग्रहणे प्राप्नोत्येव उद्धृतशब्दस्य क्तान्तस्य अनन्तरेव गतिर्भवति। अनन्तरग्रहणसामर्थ्यात् धातोः अनन्तरः गतिः आश्रीयते इति तात्पर्येण अत्र अयं प्रश्नः वर्तते। अतएव अभित्यस्य न भवति। अदेव अत्र नागेशोऽपि कथयति
अनन्तरञ्च अनन्तरग्रह सामर्थ्यात् गत्या क्षेप्तधाति निरूपितम् आनन्तर्यं बोध्यम् इति अनेन ज्ञायते यथा पूर्वमस्माभिः उक्तमासीत्। अस्तु तावत्। अग्रे तत्र वार्तिकग्रन्थः गतेरनन्तरग्रहणम् अनर्थकं गतिर्गताविति वचनात्। गतेः गतिरनन्तरः इति सूत्रे अनन्तरग्रहणम् अनर्थकं वर्तते। कथं? गतिर्गताविति वचनात्। गतेः अनन्तरग्रहणम् अनर्थकं किं? गतिर्गतो इति वचनात् गतौ परतः गतेः अनुदात्तत्वम् उच्यते तद्बाधकं भविष्यति। एतदर्थम् अत्र अनन्तरग्रहणम् अनर्थकं वर्तते। स्वतः आनन्तर्यं प्राप्यते, तत्र पृथक्तया अनन्तरग्रहणस्य आवश्यकता नास्ति इति भाष्यकारः बोधयति। अग्रे तत्र वार्तिकग्रन्थः वर्तते। तत्र यस्य अप्रकृतिस्वरत्वं तस्मात् अन्तोदात्तत्वप्रसङ्गः उच्यते। तत्र यस्य गतेः अप्रकृतिस्वरत्वं, प्रकृतिस्वरत्वं नास्ति, तस्मात् अन्तोदात्तत्वं प्राप्नोति। केन सूत्रेण? अन्तः इति सूत्रेण। था थ घञ ता ज वित्रकाणाम् इति सूत्रेण अपि तत्र प्राप्नोति। अत्र विषये अत्र कैयटः चिन्तयति। गतिर्गतौ इति निघाते कृते अभेः प्रकृतिस्वरः नास्ति, तस्मात् तु परस्य उद्धृतशब्दस्य सतिशिष्टत्वात् थाथादिस्वरेण अन्तोदात्तत्वं प्राप्नोति। तत्कथम्? उच्यते उद्धृतशब्दे तावत् समासस्वराव्यय स्वरकृत स्वरथाथादिस्वरेषु प्राप्तेषु गतिर्गतौ इति सूत्रेण गतिस्वरः भवति। ततो अभे समासे कृते कक्षान्तर प्राप्तः थाथादिस्वरः प्राप्नोति। कृद्ग्रहण परिभाषया उद्धृत शब्दस्य अक्तन्तत्वात् तथा ही समासे कृते समासान्तत्वं प्राप्नोति। ततः तदपवादः कृत्स्वरेण उदात्तत्वं प्राप्नोति। तदपवादः थाथादिस्वरः प्रसङ्गः एवं रूपेण अत्र कैयटः व्याख्याति। नागेशोऽपि अत्र कृद्ग्रहण परिभाषेति इति प्रतीकमादाय कैयटस्य अत्र वक्ति। यद्यपि अग्रे इयं ज्ञापनीया इति, अर्थात एषा परिभाषा अत्र न प्रवर्तते इति ज्ञापनीया वर्तते। नाद्यापि एषा सिद्धा, तथापि व्याकरणान्तर प्रसिद्धा वर्तते। संयोगात् सूत्रभाष्योक्त लक्ष्यानुरोधेन च इयमपि लक्ष्य संस्कारिका परिभाषा वर्तते। अतः अत्र तस्य चिन्तनं कृतं वर्तते। अग्रे तु सूत्रकृतापि बोधिताश्रयणः इत्येतावत् बोध्यते इति बोध्यम् एवं रूपेण अत्र नागेशो व्याख्यातवान्। अग्रे तावत् वार्तिकग्रन्थः वर्तते। प्रकृतिस्वरवचनाध्यनन्तोदात्तत्वम्। प्रकृतिस्वरवचनसामर्थ्यात् अन्तोदात्तत्वं न भविष्यति। यद् गतिर्गतौ इति सूत्रेण प्राप्यते, थाथादिस्वरेण प्राप्यते, तस्य विषयं कथयति। यदि हि स्यात् प्रकृतिस्वरवचनम् इदानीं किमर्थं स्यात् अर्थात् व्यर्थं स्यात्। अतः अत्र न प्राप्ते इति थाथादिस्वरे गतिस्वरः आरभ्यमाणः तद्बाधकः भवति इत्येवम् एतस्य तात्पर्यम् आयाति। पुनः प्रश्नः भवति प्रकृतिस्वरवचनं किमर्थमिति चेत् एकगत्यर्थम्। अत्र प्रकृतिस्वरवचनम् अर्थात् अनेन गतिरनन्तरः इति सूत्रेण यः पूर्वपति प्रकृतिस्वरः भवति तस्य किं प्रयोजनम् इति प्रश्नः। प्रकृतिस्वरवचनं किम् अर्थम् इति चेत् एकगत्यर्थम्। यह एकः गति तदर्थमेतस्यात् प्रकृतं प्रहृतम् इत्यादिषु। यत्र गतिद्वयं वर्तते तत्र न प्रवर्तेत। एतदर्थम् अत्र प्रकृतिस्वरवचनम् अत्र कृतं वर्तते। एवमेव अर्थमेव तर्हि अनन्तरग्रहणं कर्तव्यं तत्र यथा स्यात्। अत्र अनन्तरग्रहणस्य प्रयोजनम् अत्र भाष्यकारः वदति। सः कथयति एवमर्थमेव तर्हि अनन्तरग्रहणं कर्तव्यम्। अर्थात् एकः एव गतिः यत्र भवति, एका एव गतिः, गतिसंज्ञा कः वा, तत्रैव अत्र एतत् सूत्र प्रवर्तते पूर्वप्रतिस्वरविधानाय। यत्र तु गतिद्वयं वर्तते तत्र न प्रवर्तते। अतएव अनन्तरग्रहणम् अत्र कर्तव्यं। तेन अत्र भवति, अन्यत्र न भवति। उच्यते क्रियमाणेऽपि अनन्तरग्रहणे अत्र न सिद्ध्यति। किं कारणं?
गतिरनन्तरं पूर्वपदं प्रकृतिस्वरं भवति इति चेते यश्चात्र गतिरनन्तरः नासौ पूर्वपदं यच्च पूर्वपदं नासौ अनन्तरः। किं तात्पर्यम् एतस्य? तात्पर्यम् एवं वर्तते, गतिरनन्तरं पूर्वपदं प्रकृतिस्वरं भवति इति भवान् कथयति। यश्चात्र गतिरनन्तरः नासौ पूर्वपदं, यतो हि पूर्वपदत्वेन तत्र प्र इति वर्तते, गतिः वर्तते। गतिरनन्तरः यः क्री इति वर्तते प्रकृतम् इत्यत्र तत्पूर्वपदं नास्ति। यच्च पूर्वपदं वर्तते प्र इति नासौ अनन्तरः, सः अनन्तरः नास्ति। तो अपूर्वपदार्थं तर्हि इदं वक्तव्यम्। अत्र पूर्वपदस्य इत्यस्थाने अपूर्वपदार्थं तर्हि इदं वक्तव्यम्। अपूर्वपदस्यापि गतेः प्रकृतिस्वरत्वं यथा स्यात् इति चिन्तनं भवति। अत्र कश्चन विचारः अत्र कैयटेन कृतः वर्तते, सोऽपि अस्माभिः द्रष्टव्यः। एवमर्थमेव इति अत्र भाष्यग्रन्थः वर्तते। एवमर्थमेव तर्हि अनन्तर्ग्रहणं कर्तव्यं। तद्विषये अत्र कैयटः कथयति, कक्ष्यान्तरप्राप्तस्यापि थाथादिस्वरस्य बाधनार्थम् अनन्तर्ग्रहणं कर्तव्यम् इत्यर्थः। यत्र हि एक एव गतिः तत्र अनन्तर्ग्रहणेन न प्रयोजनम् इत्यनेक गति सन्निधौ अप्राप्तस्य गतिस्वरस्य अनन्तर्ग्रहणेन पुनः श्रुत्या प्राप्तिः क्रियते। एतदर्थम् अत्र अनन्तर्ग्रहणम् आवश्यकं वर्तते। अत्र यः भाष्यग्रन्थः वर्तते, क्रियमाणेऽपि वै अनन्तर्ग्रहणेन सिद्ध्यति, तस्य किं प्रयोजनम्? उगतिप्रादयः इत्यत्र सुपा इति निवृत्तम्, सुप् इत्यनुवर्तते एव। तेन निष्कृतादिषु पदकार्यसिद्ध्यर्थं तत्र युगपदसुबन्तसमुदायस्य सुबन्तत्वाभावात् समासस्य अप्रसंगात् क्रमेण असौ विधेयः। ततः अभिशब्दस्य उद्धृतशब्देन समासे सति अभिशब्दः एव पूर्वपदं न उत्शब्दः इति पूर्वपदस्य गतेः प्रकृतिस्वरः विधीयमानः सति सत्यपि अनन्तर्ग्रहणे अपूर्वपदत्वात् उदः न प्राप्नोति एवं रूपेण अत्र उक्तं वर्तते। अत्र यत् कथनं भाष्यकारस्य वर्तते, यत् अपूर्वपदार्थं तर्हि इदं वक्तव्यं, तस्य किं तात्पर्यम्? उच्यते श्रुत्या प्रकरणं दुर्बलं बाध्यते। श्रुत्या अत्र यथा भवन्तः जानन्ति, अत्र मीमांसा ग्रंथे तत्र श्रुति इत्यादि विषये यत् स्वरूपं वर्तते तद्विषये अहं चिन्तयति। श्रुति प्रकरण लिंगादि विषये तत् श्रुतिः सर्वथा प्रबला भवति। अनन्तरं प्रकरणस्य स्वरूपं वर्तते, लिंगस्य स्वरूपं वर्तते। तद्विषये उच्यते अत्र श्रुत्या तत्र प्रकरणं दुर्बलं तर्हि बाध्यते। तत्र योग विभागः क्रियते। गतिः इति एकः योगः, गतिः पूर्वपदं प्रतिस्वरः भवति, ततः अनन्तरः इति योगः। गति अपूर्वपदमपि प्रकृत्या भवति, गतिः अपूर्वपदमपि प्रकृत्या भवति। एवं रूपेण एतस्य विषये अत्र चिन्तितवान् कैयटः। अत्र अपूर्व पदार्थं तर्हि इदं वक्तव्यं पूर्वपदस्यापि गतेः प्रकृतिस्वरत्वं यथा स्यात् इति विषये अत्र चिन्तयति तावत् कात्यायनः। सः कथयति अपूर्वपदार्थमिति चेत् कारकेति प्रसङ्गः, अपूर्वपदार्थमिति चेत् कारकेति प्रसङ्गः भवति। आगतः दूरादागतः, आगतः इति तत्र पूर्वपदत्वेन, दूरादागतः इति अपूर्व तत्र कारकपूर्वपदत्वेन अत्र स्वरूपं वर्तते। स यथैव गतिः गतिपूर्वपदस्य भवति, आगतः इत्यत्र एवं कारकपूर्वपदस्यापि दूरादागतः इत्यत्र प्राप्नोति। तदा कथं स्यात्? उच्यते सिद्धं तु गतेः अन्तोदात्ता प्रसङ्गात्। सिद्धमेतत् कथं? यत् अन्तः थाथ घय ताज वित्रकाणाम् इत्येतद् गतेर्न प्रसक्तव्यम्। अत्र गते न भवति। किं कृतं भवति? कृत्स्वरापवादः अयम्।
अतः अन्तस्य उदात्तं विदधाति तत्र गतिरनन्तः इत्यस्य अवकाशः प्रकृतं प्रहृतम् अन्तः थाथ घयक्ता जवित्रकाणाम् इत्यस्य अवकाशः दूरादागतः दूराद्यातः इह उभयं प्राप्नोति आगतः दूरादागतः तो अन्तः थाथ घयक्ता जवित्रकाणाम् इत्येतत् अत्र विप्रतिषेधेन भवति यथा अतेन अन्तोदात्तता आयाति तदा उच्यते अवश्यं गतेस्तत् प्रकृतिभ्यं भेदः प्रभेदः इत्येवमर्थम् अर्थात थाथा जवित्रकाणाम् इत्येतत् अत्र एतस्य प्रसक्तिः प्रभेदः इत्यत्र न स्यात् अतः अवश्यं गतेस्तत् प्रसक्तव्यम् इत्येवमर्थम् अत्र अनन्तरग्रहणं कृतं वर्तते अतएव अत्र अग्रे उच्यते अत्र एवं तर्हि योग विभागः करिष्यते अत्र योग विभागः करणीयः स्यात् कथं योग विभागः करणीयः स्यात् अत्र अन्तः थाथ घय जवित्रकाणाम् इति एकः योगः ततः क्तः यतोहि अत्र एवमस्ति स्वरूपम् एतेषां सूत्राणां तावत् यत् अत्र सूत्राणां यः क्रमः अत्र सः उच्यते तावत् अत्र क्रमः एवमस्ति यत् अत्र सूत्रस्य यत् स्वरूपम् अत्र वर्तते एतस्मिन् प्रकरणे तत्र गतिरनन्तरः इत्यस्य सूत्रात् प्राक् अत्र तृतीया कर्मणि इति सूत्रं वर्तते ततः पूर्वहीने द्वितीया कर्मधारय निष्ठा ते च एवं अत्र सूत्राणां स्थितिः वर्तते एवं अत्र एतत् सूत्रं यद्वर्तते अत्र थाथादिस्वर विधायकं तत्सूत्रं वर्तते तत्र गतिरनन्तः इत्यस्य अनन्तरं पूर्वम् अन्तः इति सूत्रं वर्तते यत् उत्तरपदस्य अन्तः उदात्तः भवति अनन्तरं थाथ घयक्ता जवित्रकाणाम् इति सूत्रं वर्तते तो एतत् सूत्रं गतिरनन्तरः इत्यस्य पश्चात् उपदिष्टं वर्तते अतः अत्र परत्वं सिद्ध्यते इति कृत्वा अत्र उच्यते परत्वात् अनेन कार्यं जायते इत्थम् अत्र पूर्वम् उक्तमासीत् अतएव अत्र योग विभाग विषये तथैव चिन्तयति एवं तर्हि योग विभाग करिष्ये अन्तः थाथ घय जवित्रकाणाम् इत्येवम् एकः योगः वर्तते अत्र त इत्यस्य अनुवर्तनम् अत्रावेदे अक्तान्तम् उत्तरपदम् अक्तः इति ततः भवति तेन अक्तान्तर उत्तरपदम् अन्तोदात्तं भवति अत्र कारकोपदग्रहणम् अनुवर्तते अर्थात् गतिकारकोपद इत्यस्यापि अत्र अनुवृत्तिर्भवति तेन गतिग्रहणम् अत्र निवृत्तं जायते अग्रे उच्यते अथवा उपरिष्टात् योग विभागः करिष्यते उपरिष्टात् योग विभागः करिष्यते इत्यस्य किं तात्पर्यम् यतोहि एतत् इतः पूर्वं यत् सूत्रं वर्तते अत्र किं सूत्रं सूत्रमस्ति अत्र सूपमानातक्तः इति सूत्रं वर्तते सूपमानातक्तः इत्यत्र इत्यस्मातक्तः इत्यस्य अनुवृत्तिर्भवति अनन्तरं सूत्रं वर्तते संज्ञाया मनाचितादीनाम् इति सूत्रं वर्तते एतेषां सूत्राणां विषये अत्र चिन्त्यते एतानि यानि सूत्राणि सन्ति यतोहि थाथ घयक्ता जवित्रकाणाम् इति सूत्रं यद् वर्तते तस्मात् अनन्तरमेव सूपानात् अक्तः इति सूत्रम् अनन्तरं संज्ञायाम् अनाचितादीनाम् इति सूत्रं वर्तते अनन्तरं
प्रवृद्धादीनां च इति सूत्रं वर्तते। इति सूत्रक्रमः। प्रथमं सूत्रम् अन्तः इति अधिकारसूत्रम्, अपरं थाथ घञक्ताज वित्रकाणाम् इति सूत्रम्, अनन्तरं सुप्मानात् क्तः इति सूत्रम्, अनन्तरं संज्ञा मनाचितादीनाम् इति सूत्रम्, अनन्तरं प्रवृद्धादीनां च इति सूत्रम्। अतः अत्र अथवा इत्यादिना भाष्यकारः वदति उपरिष्टाद् योग विभागः करिष्यते। सुप्मानात् क्तः संज्ञया मनाचितादीनां प्रवृद्धादीनां च इत्येवं रूपेण उच्यते। ततो वक्ष्यामि कारकात्। अनन्तरं कारकात् दत्तश्रुतयोरेवाशिषि इति सूत्रं वर्तते। तेन कारकात् इति एवं पृथक्तया योग विभागः करिष्यते। अर्थात् एवम् अस्ति योग विभागानां क्रमः। प्रथमः योगः अन्तः इति अधिकाररूपेण, द्वितीयः योगः थाथ घञक्ताज वित्रकाणाम् इति, तृतीयः सुप्मानात् क्तः, चतुर्थः संज्ञामनचितादीनां, पंचमः प्रवृद्धादीनां च, अनन्तरं यत् सूत्रं वर्तते कारकात् दत्तश्रुतयोरेवाशिषि, तत्र कारकात् इति योगः एकः क्रियते। अनन्तरं दत्तश्रुतयोरेवाशिषि इति उच्यते। एवम् अत्र क्रमः भाष्यकारेण कथितः वर्तते योगविभागस्य। तेन किं सिद्ध्यति इति विषये वयं चिन्तयामः। तत्र गतिग्रहणं निवृत्तम् इत्यस्य तात्पर्यं किमस्ति इति यत् पूर्वम् अत्र उच्यते। गतिग्रहणनिवृत्तं केवलं तत्र यः योगः पूर्वं कृतः वर्तते अन्तः थाथ घञ जवित्रकाणां सुपानत इत्यत्र उक्तः केवलम् अत्र उच्यते। एवं यदा योग विभागः करिष्यते तदा अत्र कारकोपदग्रहणम् अनुवर्तते, गतिग्रहणं निमित्तं भवति। विषये अत्र चिन्तयति तावत् कैयटः सः कथयति यत् गतिग्रहणनिमित्तम् इत्युच्यते तर्हि विशुष्कः इत्यादौ कृतस्वरेण उत्तरपदाद्युदात्तं प्राप्नोति, शुष्कधृष्टौ इत्याद्युदात्तत्वस्य विधानं दृश्यते। अन्तोदात्तं च इह इष्यते इति आशंकां प्रकट्य अत्र भाष्यकारः कथितवान् यत् कारकोपदग्रहणम् अनुवर्तते, गतिग्रहणं निवृत्तम् इत्युच्यते। तत् दूराद् यातः इत्यादौ थाथादिस्वरेणैव अन्तोदात्तत्व सिद्धत्वात् कारकात् इत्यायं योगः गतिरनन्तरः इत्यस्य बाधकः विज्ञायते। एवं रूपेण अत्र चिन्तितं कैयटेन। अत्र अग्रे तावत् यः योग विभागः इति उक्तः तद्विषये भाष्यकारः कथयति एवञ्च कृत्वा नार्थः अनन्तर्ग्रहणेन। एवं एते ये योगाः अत्र स्वीकृताः वर्तन्ते तद्दृष्ट्या अत्र अनन्तर्ग्रहणस्य आवश्यकता नास्ति। तत्र प्रश्नः भवति तर्हि अभ्युद्धृतम् इत्यस्य वारणीं कथं स्यात्, तत्रापि गतिरनन्तरः इति सूत्रेण पूर्वपदप्रकृतिसरत्वं स्यात्। तद्विषये उच्यते उत हरितक्रियां विशिनश्चि। एकम् उदाहरणम् अत्र दत्तम्। उत हरितक्रियां विशिनश्चि। अत्र अभ्युद्धृतं यत् उत इति वर्तते तत् ह्री धातुं विशिनिष्टि। उदा विशिष्टाम् अभिविशिनष्टि, अर्थात उदा विशिष्टम विशिष्टा या हरति क्रिया ताम अभिविशिनष्टि। तत्र गतिरनन्तरः इति च प्राप्नोति, गतिर्गतौ च इति प्राप्नोति। गतिरनन्तरः इत्यस्य अवकाशः प्रकृतं प्रहृतम् इति वर्तते। गतिर्गतौ इत्यस्य अवकाशः अभ्युद्धरति उपसमादधाति इत्यत्र वर्तते। अभ्युद्धृतम् उपसंहृतम् उपसमाहितम् अत्र उभयोः प्राप्तिर्भवति। अर्थात् गतिरनन्तरः इत्यस्य प्राप्तिर्भवति, गतिर्गतौ इत्यस्य प्राप्तिर्भवति। तत्र गतिर्गतौ इत्येतद् भवति विप्रतिषेधे। अर्थात गतिर्गतौ इत्येव सूत्रम् अत्र प्रवर्तते, गतिरनन्तरः इति सूत्रं प्रवाद्यते। अतः स्वयमेव अभ्युद्धृतम् उपसमादधाति इत्यादि श्वस्तलेषु प्राप्तिरेव न स्यात्। गतिर्गतौ इति परत्वात् बाधस्य संत्वात्। अतः अत्र अनन्तर्ग्रहणस्य आवश्यकता नास्ति इत्युक्तं वर्तते। एतस्य तात्पर्यं कैयटः कथयति। किं कथयति कैयटः? सः कथयति कारकात् यः योगविभागः भवान् उक्तः भवता
तो कारकातियोग विभागे सति अनन्तर्ग्रहणम् अत्र आवश्यकं नास्ति, न कर्तव्यमित्यर्थः। कथम् उच्यते? यथा आगतः इत्यस्य गतिस्वरेण आद्युदात्तत्वे प्रकृते दूर शब्दस्य स्तो कान्तिक इत्यनेन समासः वर्तते, तथा कक्षान्तर प्राप्त्या समासः स्वरात् प्राप्नोति, तथा कृतस्वरः प्राप्नोति, तथा तस्वरः प्राप्नोति इत्येवम् उक्तस्वरे सिद्धे कारकात् इति सूत्रमत्र नियमार्थं भवति। कथं च नियमः भवति तस्य? तत्र च गतिग्रहणम् अनुवर्तते, तेन अयम् अर्थः तस्यात् कारकादेव परम गति पूर्वपदमुक्तान्तम् अन्तोदात्तम्, अर्थात् कारकादेव परम यत् गति पूर्वपदमुक्तान्तम् तत् अन्तोदात्तम् भवति, अन्यत् न भवति। तेन अभ्युद्धृतम् इत्यादि परत्वात् गतिरिघाते कृते उदात्त स्वरितानुवृत्त्या सर्वानुदात्तस्य प्रकृतिभावस्य अभावे थाथादिस्वरे च नियमेन निवर्तिते कृतस्वरेण उदः एव उदात्तत्वं भविष्यति इत्येवं रूपेण अत्र कैयटः चिन्तयितवान्। अत्र कथम् इति यत् वर्तते तद्विषये अत्र चिन्तयति। कथम् अभ्युद्धृतम् इत्यस्य सिद्धिः स्यात् अनया रीत्या अपूर्वपदत्वात् उत शब्दस्य गतिस्वरः न प्राप्नोति इत्यदर्थम् अनन्तर्ग्रहणं कर्तव्यमेव इति कृत्वा अत्र कथम् अभ्युद्धृतम् इत्युक्तं वर्तते। तदा उच्यते उत हरितक्रियां विशिनष्टि, अर्थात् उत शब्देन रे धातोः सम्बन्धात् एकः तत्र सम्बन्धात् एकः उद्धृत शब्दयोः समासः, तत्र उच्छब्दस्य पूर्वपदत्वात् भवति गतिस्वरः, पश्चात् अभिशब्दस्य समासे अभेर्गतिस्वरं बाधित्वा निघातेन भवितव्यः गतिर्गति सूत्रेण निघातः भवति। तत्र कृदुत्तर प्रकृति पद प्रकृतिस्वरेण उदः एव गतिस्वरः भविष्यति, नार्थः अनन्तर्ग्रहणेन अथवा उत हरित क्रियाम् इत्यादिना अभेर्गतित्वं प्रतिपाद्यते। तो एवं रूपेण अत्र चिन्तितम्। अग्रे तावत् अत्र भाष्यकारः स्वीयं सिद्धान्तं प्रस्तौति। एवं तर्हि सिद्धे सति यद् अनन्तर्ग्रहणं करोति तद् ज्ञाप्यति आचार्याः भवत्येषा परिभाषा कृतग्रहणे गतिकारक पूर्वस्यापि, अर्थात एवं रूपेण अनन्तर्ग्रहणं विनापि कार्यस्य सिद्धे सति तथापि यत् अनन्तर्ग्रहणं भाष्यकारः करोति सूत्रकारः करोति तेन किंचित अपूर्वं सिद्ध्यति, किंच तत् अपूर्वम् उच्यते। भवत्येषा परिभाषा कृतग्रहणे गतिकारक पूर्वस्यापि ग्रहणम्, एषा परिभाषा अत्र सिद्धा भवति। एतद् विषये कैयटः चिन्तयति यत् परविप्रतिषेधम् अनपेक्ष व्यवहित गति निवृत्त्यर्थम् अत्र अनन्तर्ग्रहणं क्रियते, न व्यवहित कार्यं न स्यात्। यदि च कृतग्रहण परिभाषा न स्यात् ततः क्तान्ते उत्तरपदे गतेः स्वरः विधीयमानः व्यवहितस्य न प्राप्नोति इति किं तन्निवृत्त्यर्थेन अन्तर्ग्रहणेन तत् कृतम् एतां परिभाषां ज्ञापयति। यत् परिभाषा ज्ञापनार्थमेव च परप्रतिषेधः अत्र न अपेक्षते, ननु च कृतग्रहणे गतिपूर्वस्यापि ग्रहणं ज्ञाप्यताम्, अर्थात् गतिकारक पूर्वस्यापि ग्रहणं ज्ञाप्यताम्। कथं न ज्ञाप्यते तदा उच्यते अत्र कारक पूर्वस्य कथं ज्ञाप्यते उच्यते पूर्वाचार्यैः तावत् एषा परिभाषा पठिता, अर्थात् पूर्वाचार्यैः परिभाषा यादृशं स्वरूपं स्वशास्त्रे निश्चितं तदेव स्वरूपम् अस्माभिः अत्रापि गृह्यते। एह अतु अनन्तर्ग्रहणेन सैव अभ्यनुज्ञायते, अर्थात् सा परिभाषा अत्र ज्ञाप्यते इत्यर्थः। प्रश्नः भवति एतस्याः परिभाषायाः ज्ञापने किमपि प्रयोजनं भवेत्, एतदर्थम् एतस्याः ज्ञापनं जायते। तदा उच्यते किमेतस्य ज्ञापने प्रयोजनम् उच्यते अवतप्तेन कुलस्थितं तयेतत् उदके विशीर्णं तयेतत् अत्र सगतिकेन स नकुलेन च समासः सिद्धो भवति। एवं रूपेण एतस्य सूत्रस्य सम्यक् विचारः अत्र भगवता भाष्यकारेण कृतं। तस्य व्याख्यानं कैयटेन नागेशेनापि सम्यक्तया विहितं। तेन एतत्सूत्रस्य विचारे एतत् निश्चितं भवति यत् सूत्रे अनन्तर्ग्रहणस्य आवश्यकता वर्तते।
अनन्तरग्रहणेन एषा परिभाषा कृतग्रहणे गतिकारकपूर्वस्यापि ग्रहणमिति परिभाषा अत्र ज्ञापिता भवति। तेन सर्वाणि यानि उदाहरणानि एतस्य सन्ति सूत्रस्य तानि सिद्ध्यन्ति इत्येव अत्र उच्यते। अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।